बृहस्पति महाग्रह नमः, शुक्र महाग्रह नमः, शनिश्चर महाग्रह नमः, राहु महाग्रह नमः, केतु महाग्रह नमः। अभीष्ट सिद्धि मे देव शरणागत बालकी भक्त्या समर्पया तुभ्यं समस्तावरुणार्चन। वज्राय नमः, खड्गाय नमः, सर्वदेवानां धूपयं प्रतिमज्यते धूपाय नमः, ऐश्वर्याय नमः, ब्रह्मणे नमः, मध्ये महालक्ष्मी नमः, एवं महाकृष्णेन रजसा वर्तमान विषय। ॐ ज्वालामालिन्ये नमः, ज्वालामालिन्ये माभयामि स्थापयामि पूजयामि। पुलकस्य पूर्वे कर्पूरपूरेण मनोहरेण सुवर्णपात्रे दर्शन्तिरेण दीपभासा संसारसेन नीराञ्जनानामि। ॐ नमो भगवते सूर्यनारायणाय कर्पूरारति समर्पयामि। कर्पूरार्थे आचमन्यं तस्मै सदा नमः। ଦେଖା ବେବି ନା, ତ ମୁହଁ ଟିକେ ଦେଖେଇ ଦେ ବାପା କରି। ନାଇଁ ନା, ବାପା ବାପା କଥା ହେବେନି, ବାପା କଥା ହେବେନି, ପୂଜାରେ ବସଛନ୍ତି। ସେ ଫୋନ୍ ନେଇକି ପଳଉଛି। भगवते तुभ्यं नमस्ते स्वाहा। दिवाकराय सर्गं स्वाहा, प्रभाकराय सर्गं स्वाहा, रविनारायणाय सर्गं स्वाहा, सुवर्णेश्वराय सर्गं स्वाहा।